कथा श्री नारायण का वचन। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् हिरण्येव विनिर्जित्य निलोक्या बुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा तथा यिनः शत्रून् येन गुप्तो जयन्द्रिते। श्री शुक उवाच कृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच औताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वोः उदरे यद्यतोरसि मुखे शिरस्यानुपूर्वात् ओङ्कारादीनि विन्यसे ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यपुष्टपर्वसु न्यसेद्हृदय ओङ्कारम् विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये षकारं शिखया दिशे एकारं नेत्रयोर्युज्यात् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधः। स विसर्गं पणन्तं तत् सर्वदिक्षु विनिर्दिशे ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ज्ञेयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरे। ॐ हरिर्विदध्यान् मम सर्वरक्षाम् न्यस्त्याङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारि चर्मासि गदेषु चाप पाशान् ददानोश्च गुणोश्च बाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः जादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः एव तु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः आयान् सिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौ माध्वनि यज्ञकल्पः स्वदंष्ट्रयोन्नीतधरोपराः रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामूग्रधर्मादखिलात्मादात् नारायणः पातु नरश्च आसात् दत्तस्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मपन्थात् सनत्कुमारो वतु कामदेवात्
अयशीर्षा मां पतिदेव हेलनात्। देवर्षिवर्य पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषा। धन्वन्तरिर्भगवान् पार्श्वपत्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादीन्द्रः। वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्कि कलैकालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायण प्राह्म उदात्त शक्तिर् मध्यं दिने विष्णुररिन्द्र पाणि। देवो परान्वै मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे ऋषिकेश उदात्त रात्रे निशीत एको वतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि रमत्समन्तात् भगवत्प्रयुक्तम्। दन्धक्ति दन्धक्त्यरिसैन्यमाशु कक्षं यथा वात सपोहुताशः। गदे सनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यचितक्रियासि। कूष्माण्डवैनायक रक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयानि। त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टि। करेन्द्र विद्रावय कृष्ण पूरितो भीमस्वनोर्हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारि सैन्यम् ईश प्रयुक्तो मम छिन्दि छिन्दि। चक्षुंषि चर्मश्चत चन्द्रच्छादय विषाम भूनां हरपाप चक्षुषा। यन्नो भयं ग्रहेभ्यो भूत केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दर्षृभ्यो भूतेभ्यो होभ्य एव वा। सर्वान्येतानि भगवन् नामरूपास्तकीर्तना। प्रयान्तु संक्षयं सत्यो येन श्रेयप्रदीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दो मयः प्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्यो हरे नाम रूपयानायुधादिनः। बुद्धेन्द्रियमनः प्राणान् पातु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः। यथैकात्यानुभावानां विकल्परहितः स्वयं
भूषणायुधलिङ्गाख्या अत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधस्तमन्ता अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातम् वर्म नारायणात्मकम् विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यम् यम् पश्यति चक्षुषा पदा वा संस्पृशेत् सत्यः सात्वसात् स विमुच्यते न कुतश्चिद्भयम् तस्य विद्याम् धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्भिचित् इमाम् विद्याम् पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गम् जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विचक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना अस्तिन्यादाय विस्मितः तास्य प्राची सरस्वत्याम् स्नात्वा धाम स्वमन्वगा श्री शुक उवाच य इदम् शृणुयात् काले यो धारयति चात्रितः तम् नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एताम् विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीम् भुभुजे विनिर्जित्य मृधे सुरा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् षष्ठस्कन्धे नारायणवर्मकथनम् नाम अष्टोत्तरम्।